ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Sriman Narayaneeyam Dashakam 11 Shloka 7. त्वदीय त्वदीय भृत्यौ अथ भृत्यौ अथ भृत्यावथ भृत्यावथ त्वदीय भृत्यावथ त्वदीय भृत्यावथ काश्यपात् तौ काश्यपात् तौ काश्यपाक्तौ काश्यपाक्तौ त्वदीय भृत्यावथ त्वदीय भृत्यावथ काश्यपाक्तौ काश्यपाक्तौ त्वदीय भृत्यावथ काश्यपाक्तौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि सुरारि वीरौ उदितौ वीरौ उदितौ वीराउदितौ वीराउदितौ सुरारि वीरा उदितौ सुरारि वीरा उदितौ दितौ द्वौ दितौ द्वौ सुरारि वीरा उदितौ सुरारि वीरा उदितौ दितौ द्वौ दितौ द्वौ सुरारि वीरा उदितौ दितौ द्वौ सुरारि वीरा उदितौ दितौ द्वौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीरा उदितौ दितौ द्वौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीरा उदितौ दितौ द्वौ। संध्या संध्या समुत्पादन समुत्पादन कष्टचेष्टौ कष्टचेष्टौ संध्या समुपादन संध्या समुपादन कष्टचेष्टौ कष्टचेष्टौ संध्या समुत्पादन कष्टचेष्टौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य लोकस्य यमौ इव अन्यौ यमौ इव अन्यौ यमाविवान्यौ यमाविवान्यौ यमौ च लोकस्य यमौ च लोकस्य यमाविवान्यौ यमाविवान्यौ यमौ च लोकस्य यमाविवान्यौ यमौ च लोकस्य यमाविवान्यौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ त्वदीय भृत्यावथ काश्यपाक्तौ सुरारि वीराउदितौ दितौ द्वौ संध्या समुत्पादन कष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ।